व्यापो नमो दिवो नमः त्वं चत्वारि वाक्पदानि स्वाहा त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्त्वं त्वं शक्तित्रयात्मकः त्वां योगिनारायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं ब्रह्म भूरभुवस्वरो स्वाहा गणादीं पूर्वमुच्चार्य व्रणादीं तदनन्तरम् अनुस्वारवरदः मनस्वरूपं नकारपूर्वरूपम् अकारं अनुस्वार शान्तिरूपं बिन्दुरुत्तररूपं नादसन्धानं संविदा सिद्धिः वैयागणेश विद्यागणकर्षे निश्रुतगायत्री छन्दः गणपतिर्देवता ओम गंगणपतये नमः स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा एकदन्तं चतुरास्तं वाचमं कुशधारणं मुदञ्जवरदं हस्तैर्विघ्नानं मोचकध्वजं रक्तान्तं गोदरं शोभवर्णकं रक्तवासरं रक्तपुष्पैर्पूजितं भक्तानुकम्पिनं देवं जगत्कारणमुच्युतम् आविर्भूतं चतुर्ध्यादौ प्रकृते प्रजात्परं देवं ध्यायते नित्यं सुयोगी योगिनान्वरः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमणपतये नमस्ते गोराय एकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमः स्वाहा एतदथर्वशीर्षयोधिते सब्रह्मभूयाय गणपते सर्वदर्शनवेदते सर्वविघ्नेन बाध्यते सवञ्जमहापापात् प्रमुच्यते सायमधियानो दिवसकृतं पापं नाशयति रात्रियानोरात्रिर्मापं सायं प्रातःप्रयजानो अपापो भवति सर्वत्राधियानोपविघ्नो भवति धर्मार्गकां मोक्षं च प्रति इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहात् दास्यति सपापीयान् भवति सहस्रावर्तनादो ययं कामं तन्तमनेन साधयेत अनेन गणपतिमभिषञ्जते सवामे भवति चतुर्ध्यामनिषञ्जपदे सविद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्या न बिभेति कदाचिनेति यो दूरवाङ्मुरैर्यते स वै श्रवणोपमो भवति यो लाजैर्यजते स यशोवान् भवति स मेधावान् यो मोदकसहस्रेण यजते स वाञ्छितफलमवाप्नोति यः साध्यसमिदभिर्यजते अष्टौ ब्राह्मणान् सम्यक् ग्राहयित्वा सूर्यव्रजस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद इत्युपनिषत् अवतु मामवतु वक्तारम् ॐ शान्तिः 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 जातवेदो मावः स्वाहा तामावः जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषाणं स्वाहा अश्वपूर्वां व्रतमद्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीरमादेवीर्जुषतां स्वाहा प्राकारामार्द्राञ्जलन्तीं तृप्तां दर्पयन्तीं पद्मे स्थितां प्रथमवर्णां दान्योपह्वये श्रियं स्वाहा चन्द्रां प्रभासाय यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे स्वाहा आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानदन्तु मायान्तरायाश्च बाह्यादतिः स्वाहा उपैतुमान् देवसखीर्निष्टमहिनाथः प्रादुर्भूतोऽसुराश्रेष्मेन कीर्तिवृद्धिं ददातु मे स्वाहा तुच्छ्रिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च तवां कृतं मे गृहात् स्वाहा गन्धसवाहरान्दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां ताम्योपह्वये श्रियं स्वाहा मनसः काममापूर्तिं वाचः सत्यमशीमहि पशूनां रूपमन्यस्य मयि श्रीश्रेयदाय स्वाहा कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासयं पद्ममालिनीं स्वाहा आपस्त्रजन्तु सिद्धानि चिक्रीतमसमे गृहे विचदेवी मातरं श्रियं वासय मे गृहे स्वाहा
आर्द्रां पुष्करिणी पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां